करोति यदि बिभीयात् दुष्कर्मा भविष्यामि दुष्कर्मेति दुःचर्मा भविष्यामीति इति सोमापौष्णं चरुम् सोमापौष्णमिति सोमापौष्णं चरुण्निः निर्वपेत् सौम्यः सौम्यो वै देवतया पुरुषः पौष्णाः पशवः स्वयैव अस्मै देवतया पशुभिस्त्वचम् पशुभिरिति पशुभिः त्वचम् करोति न दुश्चर्मा भवति दुश्चर्मेति दुःचर्मा भवति सोमारौद्रम् चरुम् सोमारौद्रमिति सोमारौद्रम् चरुण्निः निर्वपेत् प्रजाकामः सोमः प्रजाकामगिति प्रजाकामः सोमो वै रेतोधा अग्निः रेतोधा इति रेतः अग्निः प्रजानां प्रजनयिता प्रजानामिति प्रजनयिता सोमः प्रजनयितेति प्रजनयिता सोम अस्मै रेतो दधात्यग्निः अग्निः प्रजामिति प्रजनयति विन्दते प्रजागुं सोमारौद्रम् प्रजामिति सोमारौद्रम् चरुम् सोमारौद्रमिति सोमारौद्रम् चरुण्निः निर्वपेदभिचरन् सौम्यः अभिचरन्नित्यभिचरन् सौम्यो वै देवतया पुरुषः एष रुद्रः रुद्रो यदग्निः स्वाया एवैनम् देवतायै निष्क्रिय रुद्राय निष्क्रियेति निःक्रिया रुद्रायापि दधाति तादगार्तिम् आर्च्छति ऋच्छति सोमारौद्रम् चरुम् सोमारौद्रमिति सोमारौद्रम्
चरुन्निः निर्वपेत् वपेज्योगामयावि ज्योगामयावि सोमम् ज्योगामयावीति ज्योगामयावि सोमम् वै वा एतस्य रसः रसो गच्छति गच्छत्यग्निम् अग्निगुं शरीरम् यस्य ज्योगामयति आमयति देवास्य अस्य रसम् निष्क्रीणात्यग्नेः निष्क्रीणादीतिनिः क्रीणाति अग्नेः शरीरमुदा उत यदीतासुः इतासुर्भवति इतासुरिदीता असुः भवति जीवत्येव सोमा रुद्रयोर्वै रुद्रयोरिति सोमा रुद्रयोः वा एतं ग्रसितगुं होतानिः निष्खिरति स ईश्वर आर्तोरणड्वान् आर्तोरित्या अर्तोः अनड्वान् होत्रादेयः देयो वह्निः वह्निर्वै वा अनड्वान् वह्निः वह्निर्होता वह्निनैव एव वह्निमात्मानम् आत्मानग्रस्पृणोति सोमारौद्रम् चरुम् सोमारौद्रमिति सोमारौद्रम् चरुन्निः निर्वपेत् वपेद्यः यः कामयेदस्मै अस्मा आयतने भ्रातृव्यम् आयतन इत्यायतने भ्रातृव्यम् जनयेयमिति वेदिम् परिगृह्येति परिगृह्य उद्धन्यादित्युदहन्याद् अर्धम् बर्हिषः अर्धम् अर्धमिध्वस्य अभ्यादध्यादित्यभिः अर्धन्न न स्व एवास्मै अस्मा आयतने भ्रातृव्यम्
आयतनयित्यायतने भ्रातृव्यञ्जनयति जनयतीति जनयति ऐन्द्रमेकादशकपालम् एकादशकपालन्निः एकादशकपालमित्येकादश कपालम् निर्वपेत् वपेन्मारुतम् मारुतगुं सप्तकपालम् सप्तकपालम् ग्रामकामः सप्तकपालमिति सप्तकपालम् ग्रामकाम इन्द्रम् ग्रामकाम इति ग्रामकामः इन्द्रम् चैव एव मरुतः मरुतश्च स्वेन स्वेन भागधेयेन भागधेयेनेति भागधेयेन उपधावति धावति ते त अस्मै सजातान् सजातानिति सजातान् प्रयच्छन्ति यच्छन्ति ग्राम्येव भवति भवत्याहवनीयः आहवनीय ऐन्द्रम् आहवनीय इत्याहवनीये ऐन्द्रमधिश्रयति श्रयति गार्हपत्ये मारुतम् गार्हपत्य इति गार्हपत्ये मारुतम् पापवस्य सस्य विधत्यै पापवस्य सस्येति पापवस्य सस्य विधत्यै सप्तकपालः विधृत्या इति विधृत्यै सप्तकपालो मारुतः सप्तकपाल इति सप्तकपालः मारुतो भवति सप्तगणाः सप्तगणा वै सप्तगणा इति सप्तगणाः वै मरुतः मरुतो गणशः गणश एव गणश इति गणशः अस्मै सजातानिति सजातान् अवरुन्धे रुन्धे नोच्यमाने अनोच्यमान इत्यनो उच्यमाने साधयति विषम् विषमेव अनुवर्त्मानम् करोति अनुवर्त्मानमित्यनुवर्त्मानम् करोत्येतामेव निर्वपेत् वपेद्यः यः कामयेत क्षत्राय च विषे च समदम् दध्याम् समदमिति समदम् दध्यामिति इत्यैन्द्रस्य अवद्यन् ब्रूयात् अवद्यन्नित्यवद्यन् ब्रूयादिन्द्राय इन्द्रायानो अनुब्रूहि
ब्रूहीति इत्याश्राव्य आश्राव्य ब्रूयात् आश्राव्येत्याश्राव्य ब्रूयान्मरुतः मरुतो यज यजेति इति मारुतस्यावद्यन् अवद्यन् ब्रूयात् अवद्यन्नित्यवाद्यन् ब्रूयान्मरुद्भ्यः मरुद्भ्यो नो मरुद्भ्य इति मरुद्भ्यः अनब्रूहि ब्रूहीति इत्याश्राव्य आश्राव्य ब्रूयात् आश्राव्येत्याश्राव्य ब्रूयादिन्द्रम् इन्द्रं यज यजेति इति स्वे एवैभ्यः येभ्यो भागधेये समदम् भागधेय इति भागधेये समदम् दधाति समदमिति समदम् दधाति विदृगम्हानाः तिष्ठन्ति विदृगम्हाना इति विदृगम्हानाः तिष्ठन्त्येताम् एतामेव निर्वपेत् वपेद्यः यः कामयेत कल्पेरन्निति इति यथा देवतमवदाय यथा देवतमिति यथा देवतम् अवदाय यथा देवतम् अवदायेत्यवदाय यथा देवतं यजेत् यथा देवतमिति यथा देवतम् यजेत् भागधेयेनैव भागधेयेनेति भागधेयेन येनानि यथा यथं कल्पयति यथा यथमिति यथा यथं कल्पयति कल्पन्त एवैन्द्रम् एकादशकपालन्निः एकादशकपालमित्येकादशकपालम् वैश्वदेवम् द्वादशकपालम् वैश्वदेवमिति वैश्वदेवम् द्वादशकपालम् ग्रामकामः द्वादशकपालमिति द्वादशकपालम् ग्रामकाम इन्द्रम् ग्रामकामनिति ग्रामकामः इन्द्रम् चैव एव विश्वागिश्च देवान् स्वेन भागधेयेनेति भागधेयेन उपधावति धावति ते तदेव अस्मै सजातानिति सजातान् प्रयच्छन्ति यच्छन्ति ग्राम्येव भवत्यैन्द्रस्य अवदाय वैश्वदेवस्य
अवदायेत्यवदाय वैश्वदेवस्य वा वैश्वदेवस्येति वैश्वदेवस्य अपद्येत येतथा अथैन्द्रस्य ऐन्द्रस्योपरिष्टात् उपरिष्टादिन्द्रियेण इन्द्रियेणैव एवास्मै अस्मा उभयतः सजातान् परि सजातानिति सजातान् परिगृह्णाति गृह्णात्युपाधाय पूर्वयम् वासः उपाधाय पूर्वयमित्युपाधाय पूर्वयम् वासो दक्षिणा सजातानामुपहित्यै सजातानामिति सजातानाम् उपहित्यै प्रश्नियै उपहित्या इत्युपहित्यै प्रश्नयै दुग्धे प्रय्यङ्गवम् चरुन्निः निर्वपेन्मरुद्भ्यः मरुद्भ्यो ग्रामकामः मरुद्भ्यगिति मरुदेभ्यः ग्रामकामः प्रश्नियै ग्रामकामगिति ग्रामः प्रश्नियै वै पयसो मरुतो जाताः प्रश्नियै प्रियङ्गवो मारुताः खलु वै देवतया सजाता मरुतः सजाता इति सजाताः मरुत एव स्वेन भागधेयेनेति भागधेयेन उपधावति ते त एवास्मै सजातानिति सजातान् प्रयच्छन्ति ग्राम्येव भवति प्रियवती याज्यानुवाक्ये प्रियवती याज्यानुवाक्ये भवतः याज्यानुवाक्ये इति याज्यानुवाक्ये भवतः प्रियमेव एवैनम् समानानां करोति द्विपदा पुराणवाक्या द्विपदेति द्विपदा पुराणवाक्या भवति पुराणवाक्येति पुरः अनुवाक्या भवति द्विपदः द्विपद एव द्विपद इति द्विपदः एव अवरुन्धे चतुष्पदा याज्या चतुष्पदेति चतुः पदा याज्या चतुष्पदः चतुष्पद एव चतुष्पद इति चतुः पदः एव पशूनव अवरुन्धे देवासुराः
देवासुराः संयत्ताः देवासुरा इति देवा असुराः संयत्ता आसन् संयत्ता इति संयत्ताः आसन्ते ते देवाः देवाभिसः मिथो विप्रियाः विप्रिया आसन् विप्रिया इति विप्रियाः आसन्ते तेऽन्यः अन्योन्यस्मै अन्यस्मै ज्येष्ठ्याय ज्येष्ठ्यायातिष्ठमानाः अधिष्ठमानाश्चतुर्धा चतुर्धावि चतुर्थेति चतुर्धा व्यक्रामन् अग्रामन्नग्निः अग्निर्वसुभिः वसुभिः सोमः वसुभिरिति वसुभिः सोमो रुद्रैः रुद्रैरिन्द्रः इन्द्रो मरुद्भिः मरुद्भिर्वरुणः मरुद्भिरिति मरुद्भिः वरुण आदित्यैः आदित्यैः सह स इन्द्रः इन्द्रः प्रजापतिम् प्रजापतिमिति प्रजापतिम् उपाधावत् अधावत्तम् तमेतया एतया संज्ञान्यायाजयत् संज्ञान्येति संज्ञान्या अयाजयदग्नये अग्नये वसुमते वसुमते पुरोडाशम् वसुमतरिति वसुमते पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निरवपत् अवपत् सोमाय सोमाय रुद्रवते रुद्रवते शरुम् रुद्रवत इति रुद्रवते शरुमिन्द्राय इन्द्राय मरुत्वते मरुत्वते पुरोडाशम् पुरोडाशमेकादशकपालम् एकादशकपालम् वरुणाय एकादशकपालमित्येकादशकपालम् वरुणायादित्यवते आदित्यवते चरुम् आदित्यवत इत्यादित्यवते चरुम् ततः ततो वै वा इन्द्रम् इन्द्रम् देवाज्येष्ठ्याय ज्येष्ठ्यायाभि अभिसम् समजानत अजानतयः यः समानैः समानैर्मिथः मिथो विप्रियः विप्रियस्यात् विप्रिय इति विप्रियः स्यात् तमेतया एतया संज्ञान्यायाजयेत् संज्ञान्येति संज्ञान्या याजयेदग्नये अग्नये वसुमते वसुमते पुरोडाशम् वसुमत इति वसुमते पुरोडाशमष्टाकपालम् अष्टाकपालन्निः अष्टाकपालमित्यष्टाकपालम् निर्वपेत
वपेत् सोमाय सोमाय रुद्रवते रुद्रवते चरुम् रुद्रवत इति रुद्रवते चरुमिन्द्राय इन्द्राय मरुत्वते मरुत्वते पुरोडाशम् पुरोडाशमेकादशकपालम् एकादशकपालम् वरुणाय एकादशकपालमित्येकादश कपालम् वरुणायादित्यवते आदित्यवते चरुम् आदित्यवत इत्यादित्यवते चरुमिन्द्रम् इन्द्रमेव एवैनम् येनम् भूतम् भूतम् ज्येष्ठ्याय ज्येष्ठ्याय समानाः समाना संजानते जानते वसिष्ठः वसिष्ठः समानानाम् भवति भवतीति भवति हिरण्यगर्भ आपः हिरण्यगर्भ इति हिरण्यगर्भः आपोः यत्प्रजापते प्रजापत इति प्रजापते स वेद वेदपुत्रः पुत्रः पितरम् पितरगुंसः स मातरम् मातरगुंसः स सूनुः सूनुर्भुवत् भुवत्सः स भुवत् भुवत्पुनर्मघः पुनर्मघ इति पुनः मघः और्णोदन्तरिक्षम् अन्तरिक्षगुंसः स सुवः सुवस्सः स विश्वाः विश्वा भुवः भुवो अभवत् अभवत्सः स आभवत् अभवदित्यभवत् उदो उद्याम् त्यञ्चित्रम् चित्रमिति चित्रम् स प्रत्नवत् प्रत्नवन्नवीयसा प्रत्नवदिति प्रत्नवत् नवीयसाग्ने अग्ने द्युम्नेन संयता संयतेति संयता बृहद्ददन्ध तदन्ध भानुना भानुनेति भानुना निकाव्या काव्या वेदसः वेदसः शश्वतः शश्वतस्कः कल्हस्ते हस्ते दधानः दधानो नर्या नर्या पुरूणि पुरूणीति पुरूणि अग्निर्भुवत् भुवद्रयिपतिः रयिपतिरयीणाम् रयिपतिरिति रयिपतिः रयीणागुं सत्रा सत्रा चक्राणः चक्राणो अमृतानि अमृतानि विश्वा विश्वेति विश्वा हिरण्यपाणि भूतये हिरण्यपाणिमिति हिरण्यपाणिम् भूतये सवितारम् उपह्वये ह्वय इति ह्वये सचेत्ता चेत्ता देवता देव
पदम् पदमिति पदम् वाममद्य अद्य सवितः सवितर्वामम् वाममो उष्वः श्वो दिवे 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 वामम् दिवे दिवरिति दिवे दिवे वाममस्मभ्यम् अस्मभ्यगुंसावीः अस्मभ्यमित्यस्माभ्यम् सावीरिति सावीः वामस्य हि क्षयस्य क्षयस्य देवभूरेः भूरेरया अया धिया धिया वामभाजः वामभाजस्याम वामभाज इति वामभाजः श्यामेति श्याम बडिच्छा इच्छा पर्वतानां खिद्रम् खिद्रम् बिभर्षि बिभर्षि पृथिवी पृथिवीति पृथिवी प्रया या भूमि भूमि प्रवर्तति प्रवर्तति मह्ना मह्ना जिनोषि जिनोषि महिनी महिनीति महिनी सोमासस्त्वा त्वा विचारिणी विचारिणि प्रति विचारिणीति विचारिणी प्रतिष्ठो भन्ति सोभञ्जग्दुभिः अग्दुभिरित्यग्दोभिः प्रया या वाचम् वाचन्न न हेषन्तम् हेषन्तम् पेरुम् पेरुमस्यसि अस्यस्यर्जुनी अर्जुनीत्यर्जुनी रुदोदरेण सख्या सख्या सचेया सचेययः यो मान नरिष्येत् ऋष्येद्धर्यश्व हर्यश्व पीतः हर्यश्वेति हरि अश्व पीत इति पीतः अयय्यः यः सोमः सोमोऽन्यधायि न्यधायस्मे न्यधायीति अधायि अस्मे तस्मै अस्मे इत्यस्मे तस्मा इन्द्रम् इन्द्रम् प्रदिरम् प्रदिरमेमि प्रदिरमिति प्रदिरम् यें यच्छ अच्छेद्यच्छ आपान्तमन्युसृबलप्रभर्मा आपान्तमन्युरित्यापान्तमन्युः त्रिबलप्रभर्माधुनिः त्रिबलप्रभर्मेति त्रिबलप्रभर्मा धुनिः शिमीवान् शिमीवान् शरुमान् शरुमागुम् ऋजीषि शरुमानिति शरुमान् ऋजीषेत्यृजीषे सोमो विश्वानि विश्वान्यतसा अतसा वनानि वनानि नार्वार् अर्वागिन्द्रम् इन्द्रम् प्रतिमानानि प्रतिमानानि देभुः प्रतिमानानि प्रतिमानानि देभुरिति देभुः प्रसुवानः सुवानः सोमः सोमऋतयोः ऋतयोश्चिकेत ऋतयोरित्यृतयोः चिकेतेन्द्राय इन्द्राय ब्रह्मा
जमदग्निः जमदग्निरर्चन् अर्चन्नित्यर्चन् वृषा यन्दा यन्दासि असि शवसः शवसस्तुरस्य तुरस्यान्तः अन्तर्यच्छ यच्छ गृणते गृणते धर्त्रम् धर्त्रम् दृगुंहा दृगुंहेति दृगुंहा सबाधस्ते सबाध इति सा बाधः ते मदम् मदम् च शुष्मयम् शुष्मयम् च ब्रह्म ब्रह्म नरः नरो ब्रह्मकृतः ब्रह्मकृतः सपर्यन् ब्रह्मकृत इति ब्रह्म कृतः सपर्यन्निति सपर्यन् अर्को वायज यत्तुरते तुरते सोमचक्षाः सोमचक्षास्तत्र सोमचक्षा इति सोमचक्षा तत्रे इन्द्रः इन्द्रो दधते दधते पृत्सो पृत्सो तुर्याम् पृथ्वीति पृथ्सो तुर्यामिति तुर्याम् पषर्ते ते विष्णो विष्णवासः आस आगृणोमि कृणोमि तत् तन्मे मे जुषस्व जुषस्व शिपिविष्ट शिपिविष्ट हव्यम् शिपिविष्टेति शिपिविष्ट हव्यमिति हव्यम् वर्धन्तु त्वा सुष्ठुतयः सुष्ठुतयो गिरः सुष्ठुतय इति स्तुतयः गिरो मे यूयम् यूयम् पाद स्वस्तिभिः स्वस्तिभिः सदा स्वस्तिभिरिति स्वस्तिभिः सदा नः न इति नः प्रदद तत्ते ते अद्य शिपिविष्ट शिपिविष्ट नाम शिपिविष्टेति शिपिविष्ट नामार्यः आर्यः शगुंसामि शगुंसामि वयुनानि वयुनानि विद्वान् विद्वानिति विद्वान् तन्त्वा त्वा गृणामि तवसम् अतवीयान् क्षयन्तमस्य अस्य रजसः रजसः परागे परागयति परागे किमित् इत्ते ते विष्णो विष्णो परिचक्ष्यम् परिचक्ष्यति विष्णो परिचक्ष्यम्भोर परिचक्ष्यमिति परिचक्ष्यम् भूत्प्रयत यद्ववक्षे ववक्षे शिपिविष्टः शिपिविष्टो अस्मि शिपिविष्ट इति शिपिविष्टः अस्मीत्यस्मि मा वर्पः वर्पो अस्मत् अस्मदप अपगूहः गूह एतद्यत् यदन्यरूपः अन्यरूपः समिधे अन्यरूप इत्यन्य रूपः समिधे बभूथ समिध इति समिधे बभूथेति बभूथ अग्ने दाः
दादासुषे दासुषे रयिं वीरवन्तम् परेणसम् वीरवन्तमिति वीरवन्तम् परेणसमिति परिणसम् शिशीहिनः नः सोनुमतः सोनुमत इति सोनुमतः दानः नो अग्ने शतिनः शतिनो दाः सहस्रिणः सहस्रिणो दुरः दुरो न वाचम् वादग्श्रुत्यै श्रुत्या अपावृधि वृधेति वृधे प्राचेद्या वा पृथिवी प्राचीति प्राची या वा पृथिवी ब्रह्मणा या वा पृथिवी द्या वा पृथिवी ब्रह्मणा गृहे गृहे सुवः सुवर्ण न शुक्रम् शुक्रमुषसः उषसो विदिद्युदुः दिद्युदुः अग्निर्दाः द्रविणम् वीरपेशा अग्निः वीरपेशा इति वीरपेशाः अग्निर्ऋषिम् ऋषयः यः सहस्रा सनोतीति सनोति अग्निर्दिवि दिवि हव्यमा धामानि विभृता पुरुत्रा विभृते दिवे भृता पुरुत्रेति पुरुत्रा मानः नो मर्धीरा आतु तु भरेति भरा घृतन्न न भूतम् तनोररेपाः अरेपाः शुचि हिरण्यम् तत्ते ते रुक्मो न रोचत स्वधावगिति स्वधावः उभे सुश्चन्द्र उभे इत्युभे सुश्चन्द्र सर्पिषः सुश्चन्द्रेति सुश्चन्द्र सर्पिषो दर्वी श्रीणीशे दर्वी इति दर्वी श्रीणीश आसने उदो नः उदो युदो न उत्पुपूर्या उक्षेषु शवसस्पदे पद स्तोत्रभ्यः इति स्तोत्रभ्यः भरेति भरा वायो शतम् वायो इति वायो शतकम् हरिणा युवस्व पोष्यानामिति पोष्यानाम् उत वाते ते सहस्रिणः रथः आयातु
पाजसा पाजसेति पाजसा प्रयाभिः याभिर्यासि यासि दाश्वागुंसम् दाश्वागुंसमच्छा अच्छा नियुद्भिः नियुद्भिर्वायो नियुद्भिरिति नियुद्भिः वायविष्टये इष्टये दुरोणे दुरोण इति दुरोणे निनः नो रयिम् रयिगुं सुभोजसम् सुभोजसंयुवा सुभोजसमिति सुभोजसम् युवेह इह निवीरवत् वीरवद्गव्यम् वीरवदिति वीरवद् गव्यमश्वियम् अश्वियम् च राधः राध इति राधः रेवतीर्नः नः सधमादः सधमाद इन्द्रे सधमाद इति सधमादः इन्द्रे सन्दो सन्दो तुविवाजाः तुविवाजा इति तुविवाजाः शुभन्तो याभिः याभिर्मदेम मदेमेति मदेम रेवागुम् इद्रेवतः रेवतस्तोता स्तोता स्यात् स्यात् त्वावतः त्वावतो मघोनः त्वावत इति त्वावतः मघोन इति मघोनः प्रेत इदो ओ हरिवः हरिवः श्रुतस्य हरिव इति हरिवः श्रुतस्येति श्रुतस्य आदित्येभ्यो भुवद्वद्भ्यः भुवद्वद्भ्यश्चरोम् भुवद्वद्भ्य इति भुवद्वद्भ्यः चरुन्निः निर्वपेत् वपेत् भूतिकामः भूतिकाम आदित्याः भूतिकाम इति भूतिकामः आदित्या वै वा एतम् भूत्यै भूत्यै प्रतिनुदन्ते नुदन्ते यः योऽलम् अलम् भूत्यै भूत्यै सन्भूतिम् भूतिर्न न प्राप्नोति प्राप्नोत्यादित्यान् प्राप्नोतीति प्राप्नोति आदित्यानेव एव भुवद्वतः भुवद्वतः स्वेन भुवद्वत इति भुवद्वतः स्वेन भागधेयेन भागधेयेनोप भागधेयेनेति भागधेयेन उपधावति धावति ते तदेव एवैनम् भूतिम् गमयन्ति गमयन्ति भवति भवत्येव एवादित्येभ्यः आदित्येभ्यो धारयद्वद्भ्यः धारयद्वद्भ्यश्चरम् धारयद्वद्भ्य इति धारयद्वद्भ्यः चरुन्निः
निर्वपेद वपेदपरुद्धः अपरुद्धो वा अपरुद्ध इत्यपरुद्धः वापरुध्यमानः अपरुध्यमानो वा अपरुध्यमान इत्यपरुध्यमानः वादित्याः आदित्या वै वापरोद्धरः अपरोद्धर आदित्याः अपरोद्धर इत्यपरोद्धरः